नमो नमः। अहम अंजलि जोशी। सर्वेषां हार्दं स्वागतम्। संस्कृत भारती पश्चिम महाराष्ट्र प्रान्तस्य गीता प्रवचन शृङ्खलायाः षोडशं सत्रं शृणुमः। अश्विन मासस्य पवित्रावसरे दैवासुर संपद विभाग योगं ज्ञातुं वयं सर्वे समागताः। तर्हि अस्माकम् अखिल भारतीय प्रचार प्रमुखः माननीयः श्री शिरीष भेडसगांवकर महोदयः अस्मान् अनुगृह्णाति। तस्मात् पूर्वं गीता ध्यान श्लोकेन कार्यक्रमम् आरभामहे। लीला वाग्मारे भगिनी। आं भगिनी, धन्यवादः। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथिता पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय स्तोत्रवैत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदे कैवर्तक केशवः पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधना बोधितम् लोके सज्जन षट्पदैरहरः पेपीयमानं मुदा भूयात् भारत पंकजं कलिमल प्रध्वंसि न श्रेयसे मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् ततो जयमुदीरयेत्। ॐ शान्ति शान्ति शान्ति। धन्यवाद भगिनी। अद्यतन विषयं वर्णयतु इति महाभागं सविनयं प्रार्थये। सर्वेभ्यः नमस्कारः। गतमासे 15 अध्यायस्य चिन्तनं वयं कृतवन्तः। अन्ते इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ इति भगवान् उक्तवान्। अत्यन्तं गुह्यं तादृशम् इदं शास्त्रं भगवता श्रीकृष्णेन अर्जुनाय कथितम्। क्षरपुरुषः कः, अक्षरपुरुषः कः, पुरुषोत्तमः कः, एतत्
सर्वं भगवता विवृतम्। एतत् सर्वं यः जानाति सः मां प्राप्नोति इति अपि भगवता उक्तम्। भगवान् तु अत्यंत करुणासागरः। पुनः तस्य शिष्यः, सः तु शिष्योत्तमः। अर्जुन, शिष्यस्तेऽहं चादिमां त्वाम् इति तेन आरम्भे एव उक्तमस्ति। अतः एतादृशः सखा शिष्यः, तस्य मनः भगवान् अवगच्छति। एतद् अत्यन्तं गुह्यतमं शास्त्रं यद् मया कथितं, तत् शास्त्रं यः जानाति सः कीदृशः भवति। पुनः यः न जानाति तस्य कथं, तस्य किं भवति, सः कीदृशः। एतादृशः प्रश्नः अर्जुनस्य भगवान् तत् आरभते। अस्मिन् अध्याये एतादृशं ज्ञानं येन प्राप्तं सः दैवी सम्पत् युक्तः जनः। सः कीदृशः भवति। तत् कर्तुम् अस्मिन् अध्याये भगवतः कथनम् आरभते। आरम्भे एव दैवी गुणयुतः, तस्य दैवी गुणः के तद् भगवान् कथयति। अभयं सत्त्व संशुद्ध, ज्ञान योग व्यवस्थित, दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्, अहिंसा सत्यम अक्रोध त्याग शांतिरपैशुनम दया भूतेष्वलोलुप्तम मार्दवम हरीरचाप तेज क्षमा धृति शौच अद्रोहो नातिमानता भवन्ति संपदम दैवीम अभिजातस्य भारत। हे भारत, यहाँ दैवी संपद वान जनः दैवी संपदम अभिजातस् एतादृशः गुणः, षड्विंशतिः गुणाः अत्र कथिताः सन्ति। तत्र प्रथमम् एव भगवान् वदति अभयम्। निर्भय, कस्मादपि न सः बिभेत्, यतोहि सर्वत्र सः आत्मस्वरूपमेव पश्यति। एतद् आत्मस्वरूपमेव सर्वत्र विद्यते, सः परमात्मा एव सर्वत्र अनुभूयते, अतः अन्यः कोऽपि नास्ति एव। अतः यस्य मनः एतादृशं परमात्मस्वरूपं जातमस्ति, भगवता सह युक्तः जातः, तादृशः
तस्य भयं न भवति एव, कारणम् इतोपि यतोहि अन्यः कोऽपि न भवति एव, अतः अभयम्। पुनः सत्त्वसंशुद्धिः। सत्त्वसंशुद्धिः इत्युक्ते यस्य मनसः रजो मलः तमो मलः निर्गतः, शुद्ध सत्वगुणः यत्र विद्यते, एतादृशः जनः स्वमनसि परमात्मनः प्रतिबिम्बं सम्यक् अनुभवितुं शक्नोति। शुद्ध सत्वगुणे एव परमात्मनः बिम्बं स्पष्टम् अवगम्यते। अतः सत्वसंशुद्धि, यतः रजोमलः निर्गतः अस्ति, तमोमलः अपि निर्गतः अस्ति, तादृश पूर्णतः प्रकाशमयं यस्य मनः ज्ञानयोगव्यवस्थितः। ज्ञानं च योगम्, अत्र यः स्थितः अस्ति, ज्ञानं परमात्मनः ज्ञानं, यत् सर्वत्र सर्वं खलु इदं ब्रह्म इति एतादृशं ज्ञानं येन प्राप्तं, पुनः तेन सह यः युक्तः जातः योगः अथवा योगः इत्युक्ते कर्मयोगः इति अपि अर्थः भवितुम् अर्हति। तेन निष्कामकर्मयोगः येन आचर्यते सः ज्ञानमपि तस्य अस्ति, कर्मयोगः अपि यः आचरति, तत्र यः स्थितः जनः ज्ञाने अपि योगे, ज्ञानयोगव्यवस्था। दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जव। दानं स्पष्टमस्ति, दमः इन्द्रियाणां संयमनं यः करोति। यज्ञ चतुर्थे अध्याये यज्ञस्य विविधाः प्रकाराः कथिताः सन्ति। तत्र ज्ञानयज्ञः सर्वश्रेष्ठः। अतः एतादृशं भगवतः यजनं यः करोति, स्वाध्यायः या नित्य स्वाध्यायरतः, स्वाध्यायः स्वस्य अध्ययनं। स्वाध्याय इत्युक्ते रूढार्थेन शब्दशः यदि अर्थं पश्यामः तर्हि वेदाध्ययनम् इति अर्थः स्वाध्यायः। परन्तु स्वस्य अध्ययनम् इति अपि यदि वयं विग्रहं कुर्मः तर्हि यः आत्मनि पश्यति, आत्मनः अध्ययनं करोति, स्वचित्तवृत्तीनां सम्यक् अध्ययनं करोति, यस्य सामान्यतः इन्द्रियाणां मुखं बहिर्मुखं भवति, तद्यदा विपरीतं भवति, विपश्यना यदा भवति, अंतर्मुखम इंद्रियाणां यदा भवति, आत्मनि एव यः पश्यति, स्वस्य चेतसः दोषान् पश्यति, मलं पश्यति, तत्र यदि रागः अपि न भवति, द्वेषः अपि न भवति, तर्हि शनैः शनैः मलानां स्वच्छीकरणम्। अतः एतादृशः स्वाध्यायः यस्य निरन्तरं भवति, तपः। तपः इत्युक्ते साधनं यः करोति तदा इन्द्रियाणां संयमनं करोति, नियमनं करोति, तदा यत् कष्टं भवति तत् सा शान्ततया
सहते तेन तस्य मनसि उद्वेगः न जायते। अनुकूलतां भवतु वा प्रतिकूलतां, साधनं निरन्तरं प्रवर्तते। तत्सर्वं यः ते यदि अनुकूलता भवति अथवा प्रतिकूलता, रागः द्वेषः च न भवति, सा तपः, तत्तपः। पुनः आर्जवम्, आर्जवम् इत्युक्ते सरलता। अन्ये कथमपि व्यवहारे, परन्तु एषः सरलतया एव सर्वैः सह व्यवहरति। तत्र वक्रता न, कौटिल्यं न भवति, कुटिलता न, तादृश आर्जवम्। अहिंसा, यथा यत्र येन वा कायेन मनसा वाचा यहाँ अन्यं कमपि न पीडयति, न हिनत्ति। अहिंसा तदा एव भवितुम् अर्हति यदा सर्वत्र सा आत्मस्वरूपम् एव पश्यति। पुनः सत्यं, वाण्या सा यद् अनुभूतम् अवगतं यथा अस्ति तथैव वदति, सत्य। परन्तु जनानाम् अहितं न भवेत् इति अपि यः पश्यति। सत्यं ब्रूयात्, प्रियं ब्रूयात्, एष धर्मः सत्। तत् यक्षस्य कथां वयं जानीमः। पाण्डवाः यदा वने आसन्, पिपासिताः भवन्ति, दूरं कश्चन सरोवरः दृश्यते, तडागः दृश्यते। प्रथमं सहदेवः गच्छति जलम् आनेतुं, जलं स्प्रष्टुं सः गच्छति, तथा कश्चन अदृश्यः यक्षः अवरोधं करोति। प्रथमं मम प्रश्नानाम् उत्तराणि ददातु, अनन्तरं जलं स्पृशतु। सहदेवः तं धिक्करोति, तदा सा संज्ञः। एवं नकुलः, भीमः, अर्जुनः सर्वे तत्र विसंज्ञाः भवन्ति। अन्ते धर्मराजः, सः यक्षस्य सर्वेषां प्रश्नानाम् उत्तराणि ददाति। तदा यक्षस्य एकः प्रश्नः अस्ति, कः धर्मः? तत्र युधिष्ठिरस्य उत्तरं प्रसिद्धमस्ति, यत् सत्यं ब्रूयात्, प्रियं ब्रूयात्, न ब्रूयात् सत्यम अप्रियम्, प्रियं च नानृतं ब्रूयात्, एष धर्मो सनातनः। सत्यं यथा अस्ति तथा, परन्तु प्रियं यत् कल्याणकरम् अपि भवेत्, पुनः मधुरमपि। तेन यः श्रोतः, श्रोतुः मनः न तुदयति, मनः न पीडयति। तर्हि एतादृशं मधुरं वचनं, कल्याणकरं वचनं तदेव सत्यं, सः एव धर्मः। अक्रोध, क्रोधः न भवेत्। तर्हि क्रोधः कदा भवति वयं जानीमः। ध्यायते विषयान् पुंसः, संगस्तेषुपजायते, संगात् संजायते काम, कामात् क्रोधो जायते, क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमा, स्मृतिभ्रंशात् बुद्धिनाशो,
बुद्धिनाशात् प्रणश्यति इति वयं द्वितीय अध्याये दृष्टवन्तः। यदि कामतृप्तिः न भवति तर्हि क्रोधः भवति। परन्तु यः मनसा संयमनं करोति सः अक्रोधम् आचरति। ईदृशम् एकः उत्तमः प्रसङ्गः इदानीमेव मया ज्ञातः। दत्ताजी शिंदे महोदयस्य जीवने सः प्रसङ्गः आसीत्। वयं सर्वे जानीमः यत् दत्ताजी शिंदे मराठायोद्धा, सः दिल्लीं तस्य वचनं प्रसिद्धमस्ति यत् बचेंगे तो और भी लड़ेंगे। सः दत्ताजी शिंदे या दिल्ली सिंहासने तत्र वस्तुतः सः एव तत्र सिंहासने उपविष्टः भवेत् इति आसीत्, तादृशः। परन्तु तस्य तद् अन्यं वयं त्यजामः, परन्तु तस्य जीवनस्य कश्चन एकः प्रसङ्गः अस्ति। तस्मिन् प्रसङ्गे सः यः मुस्लिं सर्दारः आसीत् तेन सह तस्य मल्लयुद्धं भवति। सः तं पातयति, तस्य वक्षसि उपविशति। शूलः तस्य हस्ते आसीत्। सः शूलेन तं मारयितुं, तं हन्तुम् उद्युक्तः आसीत्। तदा एव सः मुस्लिं सर्दारः तं तस्य दत्ताजी महोदयस्य मुखे निष्ठीवनं थुत् करोति। तस्य मनसि तत्कालं क्रोधः आयाति, परन्तु सः क्षणाभ्यन्तरे सावधानः भवति, तथा उत्तिष्ठति, तं त्यजति, तं मोचयति, तं वदति गच्छतु। अनन्तरं द्वितीयदिने पुनः युद्धं भवति। तस्मिन् युद्धे सः तस्य हननं करोति। यदा जनाः पृच्छन्ति तदा सः वदति, तस्मिन् क्षणे अहं किमर्थं तं मोचितवान्, तर्हि मम मनसि क्रोधः आगतः आसीत्। सः यदा निष्ठीवनं करोति, थुत् करोति तस्य तदा तस्य मनसि क्रोधः आगच्छति। परन्तु दत्ताजी महोदयस्य एषः अभ्यासः आसीत् यत् किमपि कार्यं क्रोधावेगे न करणीयम्। अक्रोध तस्य अभ्यासः तेन कृतः आसीत्। परन्तु अनन्तरं द्वितीयदिने सः शूरः आसीत्, तस्य हननं सः करोति, परन्तु यस्मिन् क्षणे मनसि क्रोधः उत्पद्यते, क्रोधावेगे किमपि कार्यं न करणीयम् इति तस्य चिन्तनम्। अक्रोध एतादृशः अभ्यासः करणीयः भवति। त्याग शान्तिरपैषु। त्याग सरलः, शांत। यदा मनः आत्मनि तद्रूपं भवति शान्तम्। अतः शान्ति तेन एव दत्तं यदा निष्कामं मनः, निष्कम्पं मनः, तत् अपैशुनम्। अपैशुनस्य भिन्न भिन्न अर्थाः कुत्रचित् दत्ताः सन्ति, परन्तु बहुत्रयः दत्ताः अस्ति। तर्हि तत्र पिशुनम् इत्युक्ते कस्यचित् केनचित् कथितं गुह्यम् अन्यं यदा कश्चन वदति तत् पिशुनत्वम् इति कथ्यते। अतः यः कोऽपि
यदि गुह्यं कथयति तस्य तर्हि तस्य रक्षणं करणीयम्। अन्येन सह तस्य व्यवहारः न करणीयः दुष्टभावने। एतदर्थम् अपैशुनम्। परन्तु ज्ञानेश्वर मावली भिन्न प्रकारेण तस्य अर्थं कथयति। अपैशुनम् इत्युक्ते तत्र एकास मानणे उत्तम आणि दुसऱ्यास अधम हे सोडून सर्वास सम निर्दोषपणे पाहणे हे पैशून्याचे लक्षण इति ज्ञानेश्वरी मध्ये ज्ञानेश्वर माऊली कथय। यदि कोऽपि कश्चन अधमः कश्चन उत्तमः एवं मनसि भावः न भवेत् समत्वदृष्टि सर्वत्र यदा तद् अपैशून्यम् इति अपि अर्थः। समत्वं योग उच्यते इति अपि वयं जानीमः। अतः समत्व बुद्ध्या सर्वत्र यस्य दर्शनं भवति तदा अपैशून्यम्। पुनः तेज क्षमा धृति शौच मद्रोहो नातिमान। तेज यदा विपरीत स्थितिः भवति, संकट आपत् स्थितिः भवति, आपत् स्थितौ सा धैर्येण व्यवहरति, तत्र तेजः तस्य। क्षमा यः सर्वं सहते, यथा पृथिवी दुष्टानामपि पादाघातं सहते, सर्वेषां सहनम्। अतः यः साधकः सः कस्यचित् दुर्व्यवहारेण क्षुब्धः न भवति, स क्षमा स क्षमा। तदर्थं महत् धैर्यमपि अपेक्षितम्। शौचम् अद्रोः, शौचं शुचित्वं, शुचित्वं बाह्य शौचं तु वयं जानीमः, मनसः शौचमपि अस्ति। ज्ञानेश्वर माऊली तस्य अर्थं भिन्न प्रकारेण कथयति। शौचं तत्र निष्काम सारा बाह्य आचार विवेक परिपूर्ण अंतर ऐसा पुरुष खरोखर मूर्तिमंत शुचित। बाह्य आचार हा निष्काम, निष्काम बुद्ध्या बाह्य आचार, पुनः अंतरी विवेक, आत्मानात्म विवेक, सः तस्य व्यवहारः शुचि, तत्र शुचित्वम् इति माऊली तस्य अर्थं विवृणोति। मार्दवं रीरचापलं तत् अभवत्। अद्रोहो नातिमान, अद्रोह न अतिमान। तर्हि आत्यन्तिकः अभिमानः न भवेत्, गर्वः न भवेत्, दर्पः न भवेत्। उपरि एकम् अवशिष्टं री लज्जा। तर्हि यः सत्पुरुषः अस्ति तस्य दुर्व्यवहारस्य लज्जा। यदि साधन नियमानां सः आचरणं करोति, परन्तु यदि केनचित् कारणेन कुत्रचित् लोपः भवति तर्हि तस्य लज्जा सा अपेक्षिता। एवम् एतादृशं दैवी सम्पत् कथं भवति, तस्य 26 लक्षणानि, 26 गुणाः अत्र आरम्भे एव अस्मिन् अध्याये भगवता
लक्षणानि कथितानि सन्ति। अनन्तरम् आसुरी सम्पत्, आसुरी सम्पदः षड्लक्षणानि: दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम्। दम्भ, यदहं नास्मि तदहं दर्शयितुं प्रयत्नः, सा दम्भ। दर्प, अहंकार। क्रोध, पारुष्यम, पारुष्यम कठोरता, वचने कठोरता, व्यवहारे कठोरता। अज्ञानम, एतादृशः षड् दोषः प्रमाण। अज्ञान कारणेन एव एते सर्वे भवन्ति। यत् अहं कः अस्मि, एतस्य ज्ञानं यदा न भवति, यत् प्रकृतेः संगः भवति, अतः शरीरस्य संगः भवति, इन्द्रियाणां संगः भवति, इन्द्रियाणां विषयेषु संगः भवति। अतः तेन कारणेन तत्रैव तदेव अहमस्मि इति यदि अज्ञानं भवति, तेन कारणेन एते सर्वे दोषाः आयान्ति। अतः एषा आसुरी सम्पत् इति अत्र भगवान् कथयति। एतत् सर्वं श्रुत्वा कदाचित् अर्जुनस्य मनसि प्रश्नः भवेत्। अतः भगवान् तस्य मनसः भयं निवारयत्। मा शुच सम्पदं दैवीम् अभिजातः। भवान् दैवी सम्पद्युतः अस्ति, अतः मा शुचः। तर्हि एतौ द्वौ प्रकारौ, दैवः तथा असुरः। केचन आसुराः जनाः भवन्ति, केचन दैवाः। तर्हि पूर्वं दैवी गुणसम्पत् विस्तरेण कथिता अस्ति। द्वितीय अध्याये स्थितप्रज्ञस्य लक्षणानि कथितानि, षष्ठे अध्याये योगिनः लक्षणानि सन्ति, अनन्तरं द्वादशे अध्याये भक्तानां लक्षणानि सन्ति, त्रयोदशे अध्याये ज्ञानस्य गुणाः विवृताः सन्ति, चतुर्दशे अध्याये गुणातीतस्य लक्षणानि कथितानि। एतत् सर्वं दैवी गुणसम्पत्ति। अत्र भगवान् कथयति यत् दैवी गुणानां विवरणं बहु किमपि जातम्। तर्हि असुराः कीदृशाः सन्ति? यदा चित्रं भवति तर्हि चित्रस्य सम्यक् दर्शनं केन भवति? यदि तस्य तटः, यदि तत्र शेड् भवति तर्हि चित्रस्य सम्यक् दर्शनं। तर्हि कृष्णवर्णीय यदि पृष्ठतः कृष्णवर्णः भवति तर्हि यथा चित्रं सम्यक् दृश्यते, तथैव यते आसुरगुणाः के तान् यदि वयम् अवगच्छामः, किं त्यक्तव्यमिति अवगच्छामः, तर्हि किं प्राप्तव्यं तदपि सम्यक् ज्ञायते। अतः आसुराणाम् आसुरसम्पदः सम्यक् विवरणम् अस्मिन् अध्याये अग्रे सर्वं भगवता कथितम्, वर्णनं कृतमस्ति। प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः, न शौचं नापि चाचारो न सत्यं तेषु विद्यते। प्रवृत्तिं च निवृत्तिं च जनाः न विदुः। एते असुराः जनाः
किं करणीयं किं न करणीयं, किं कर्तव्यं किं अकर्तव्यं न अवगच्छति। ते शुचित्वमपि न पालयन्ति, तेषाम् आचारः सम्यक् न भवति। पुनः सत्यं तु तेषु न विद्यते। असत्यम् अप्रतिष्ठम् इति जगतः विषये ते वदन्ति एतत् असत्यमस्ति, अप्रतिष्ठमस्ति, अनीश्वरमस्ति, अत्र ईश्वरः इति कोऽपि नास्ति। अपरस्परसम्भूत स्त्रीपुरुषयोः संयोगेन एव जगत् जातमस्ति। किम् अन्यत् कामहेतुकम्? एतत् कामहेतुना एव। एतादृशः तेषां विचारः। यथा इहवादी जनाः वदन्ति, अथवा यत् चार्वाकमतम् इति अपि कथ्यते, तादृशमेव तेषां चिन्तनं भवति। यत् ऋणं कृत्वा घृतं पिबेत्, भस्मीभूतस्य देहस्य पुनरागमनं कुतः। देहः भस्मीभूतः भवति, पुनरागमनं तु न भवति एव। अतः यावत् वयं जीवामः सुखेन जीवामः, ऋणं कृत्वा घृतं। एतादृशं तेषां चिन्तनं भवति। एतद् मतं लोकायतमतम् इति कथ्यते। जनेभ्यः रोचते एतादृशं चिन्तनम्, एषः तर्कः जनेभ्यः बहु रोचते। अतः लोकायतमतमपि इति कथ्यते। परन्तु अन्ततो गत्वा तेन जनाः सुखं न प्राप्नुवन्ति। तेन जनाः इतोपि कष्टम् अनुभवन्ति, पीडाम् अनुभवन्ति। एतां दृष्टिम् अवष्टभ्य नष्टात्मानोऽल्पबुद्धयः, एतादृशः जनः भगवान् अल्पबुद्धयः इति कथ्यते। नष्टात्मा, एते उग्रकर्माः जगतः अहितं कुर्वन्ति। अहिताः एतेषां कर्माणि उग्राणि एव सन्ति, कठोराणि सन्ति। एते निष्ठुरतया व्यवहरन्ति। तेषां कृते कोऽपि सज्जनानां विषये आदरभावः न भवति एव। पितॄणां विषये आदरभावः न भवति, गुरूणां विषये आदरभावः न भवति। तेषां काममाश्रित्य दुष्पूरं कामविकारः तेषाम् एतादृशः भवति यत् तस्य अवरोधनं न शक्यते। दम्भमानमदान्विता मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते अशुचिव्रत। एते अशुचिव्रत, एतेषां व्रतानि एतादृशानि भवन्ति। पुनः ते असद्ग्राह मोहेन असत् एव ते स्वीकुर्वन्ति। दम्भेन तेषां दम्भः भवति, मदः भवति। एते षड् ऋतवः काम क्रोध लोभ मद मत्सर एतैः एते पूर्णाः भवन्ति। कथं भवति एतेषां चिन्तनं? तर्हि ते सर्वदा निरन्तरं चिन्तामेव कुर्वन्तः भवन्ति। अग्रे किं भवेत्, मम किं भवेत्, अतः तदर्थम् अधिकम् अहं प्राप्स्यामि। चिन्ताम परिमेयाञ्च प्रलयान्तामुपाश्रित्य। येषां चिन्ता कदापि न समाप्स्यते, अन्तः एव न भवति। पुनः एते कामोपभोग परम, एतेषां कामनाः तेषामपि अन्तः न भवति। कामेन कामः जायते न जातु कामानाम् उपभोगेन शान्तिः। हविषा कृष्णवर्त्मेव भूय एवाभिवर्धते। यथा अग्नौ घृतं यदि वयं निपातयामः तर्हि अग्निः प्रवर्धते। तथैव कामानाम् उपभोगेन
काचित् कामना यदि उपभुक्ता तेन कामना शान्ता न भवति, इतोपि कामः वर्तते। रावणस्य उदाहरणं तु अस्ति एव। वस्तुतः मन्दोदरी तस्य पत्नी सा तु अत्यन्तं सतीशीलवती, प्रातस्मरणी, परन्तु कामविकारेण सः कथम् अन्धः जातः आसीत्, एतादृशः एव तेषां चिन्तनं भवति। आशापाशशतैर्बद्ध, आशापाशः तेषां न एकः, शतैः, शताधिका, सहस्र, अनन्ता, विविधाः आशाः, एवं भवेत् एवं भवेत्, एतादृशः मनोरथ। आशा नाम मनुष्याणां काचिदाश्चर्यशृङ्खला यया बद्धा प्रधावन्ति मुक्तास्तिष्ठन्ति पङ्गो। ये आशया बद्धाः सन्ति ते धावन्ति। एतद् यद् मनसि आगच्छति तत् प्राप्तुं ते निरन्तरं धावन्तः सन्ति। कोरोना काले वयम् अनुभूतवन्तः, यदा सर्वत्र बहिर्गमनं निषिद्धं, गृहे एव जनाः स्थिताः, तर्हि मम एकं मित्रं माम् उक्तवान् यत् सः मासत्रयं गृहे बद्धः आसीत्। तदा सः उक्तवान्, अहं किमर्थम् एतादृशं धावनं कुर्वन् अस्मि। तेन गृहे ये बालाः तैः सह क्रीडां न कृतवान्। जीवने कदापि अहं गृहजनैः सह अपि वार्तां न कृतवान्। कोरोना काले जनानाम् एवम् आत्मपरीक्षणं जातम्। तर्हि आशया एते जनाः धावन्तः सन्ति, यया बद्धाः प्रधावन्ति। एते कामक्रोधपरायणाः, ईहन्ते कामभोगार्थम् अन्यायेन अर्थसञ्चयम् अन्यायेन कुर्वन्ति। एतादृशः एतेषां व्यवहारः। जनानां पीडने तेषां न कोऽपि दुःखं, न किमपि दुःखं, न क्लेशः। तदेव आनन्दविषयः। इदमद्य मया लब्धम्, इमं प्राप्स्ये मनोरथम्, मम एतद् एषः मनोरथः पूर्णः, तेन इतोपि अग्रे अहम् अधिकं प्राप्स्ये। इदमस्ति तदपि मे, पुनः भविष्यति अन्यदपि तदपि मे। आम्, एकः शत्रुः मया हतः, हनिष्ये चापरानपि, अपरा अन्यं शत्रुमपि तदपि अहं हनिष्ये। ईश्वरोऽहम्, अहं भोगी, सिद्धोऽहं बलवान्, अहमेव ईश्वरः, अहमेव बलवान्, अहमेव भोगी। यथा अफजल खानः अथवा औरङ्गजेबः एतेषां चरित्राणि वयं कथां पश्यामः, कथम् एतेषां व्यवहारः आसीत्। एतादृशाः ये जनाः, ये असुराः, असुरसम्पत् येषां विद्यते, ते अहमेव सर्वं जगज्जेतुम् अहं, यथा सा अलेक्साण्डर् दि ग्रेट् जगज्जेता, जगत् जेतुं सः प्रस्थितः आसीत् स्वदेशात्, परन्तु भारते सः पराभवं प्राप्तवान्। चाणक्यः चन्द्रगुप्तस्य नेतृत्वे देशस्य 400 राज्ञाम् एकत्रीकरणं, तेन अलेक्साण्डर् पराभूतः। केवलम् 28 सैनिकैः सह स्वदेशं गत्वा मृतः। एतादृशः तेषाम् अन्तः भवति। एतेषां सर्वेषां यदि वयम् अन्तः एतादृशः एव। आढ्योऽपि जनवान् अस्मि, कोऽन्योऽस्तु सदृशं मया, मया सदृशः अन्यः कः, अहम् एव श्रेष्ठः, अहम् एव अत्र
राज्यं करोमि, मम एव शासनं भवेत्। यथा आपातकाले तदानीन्तनी प्रधानमन्त्रिणी तस्याः विरुद्धं यदा न्यायालये निर्णयः जातः, अहम् आढ्योऽपि जनवान्, कोऽन्योऽस्ति सदृशम् इंदिरा गांधी। तादृशः व्यवहारः सर्वान् सा कारागृहे बन्धितवती। यक्षे दास्यामि मोदिष्ये इत्यज्ञान विमोहे, अनेक चित्त विभ्रांत मोहयाल समावृता प्रसक्ता काम भोगेषु। एतादृशः काम भोगेषु ये प्रसक्तः आसक्तः ते अशुचौ नरके पतन्ति। तेषाम् अन्तः एतादृशः, तेषां दुर्गतिः एव। ते कथं व्यवहरन्ति? आत्मसम्भाविता। ते स्वपूजने एव धन्या, स्वस्य एव पूजनं कुर्वन्ति। स्तब्धा धनमानं मदान्विता, स्तब्धा तेषां किं वदामः, एवं दर्पः भवति, अहङ्कारः भवति। ते कमपि नमन्तुं न शक्नुवन्ति, नतमस्तकं न भवति। यजन्ते नाम यज्ञैः, बाह्यतः ते यज्ञादिकं कुर्वन्ति, परन्तु तत्र स्वनाम एव भवेत्, स्वकीर्ति एव भवेत्, स्वस्य एव प्रतिष्ठा भवेत्। अतः यज्ञः केवलं बाह्यतः दर्शनार्थं, परन्तु तत्र तेषां दम्भाय अविधिपूर्वकं यज्ञः, अविधिपूर्वकः यज्ञः। एतादृशं तेषाम् अहङ्कारं, अहङ्कारं बलं दर्पं कामं क्रोधं च संशयति मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयन्। एते अहङ्कारिणः, तेषां दर्पः एवं एतैः सर्वैः दुर्गुणैः ये परिपूर्णाः, ते स्वदेहे पुनः अन्येषां देहेषु या विद्यमानः परमात्मा तं ते द्विषन्ति। ते परमात्मानं न मन्यन्ते। यदा अन्यान् पीडयन्ति, आत्मानं आत्मनि यः विद्यमानः परमात्मा तमपि पीडयन्ति। मामात्मपरदेहेषु प्रद्विषन्तः, एते अभ्यसूयकाः, एते असूयन्ते। अतः अर्जुनं कृष्णः वदति सः अनसूयकः। परन्तु एते सर्वे एतादृशाः ये असुराः जनाः, अभ्यसूयकाः, एतान् सर्वान् तानहं द्विषतः क्रूरा संसारेषु नराधमान् क्षिपाम्यजस्रमशुभान् आसुरीष्वेव योनिषु। एतान् अहम् अशुभां योनिषु एव क्षिपामि। एतेषां कर्म संस्काराणां परिणामः एव एतादृशः भवति, यत् स्वाभाविकम् एते तादृशम् एव अग्रिमं जन्म प्राप्नुवन्ति। अजस्रम् इत्युक्ते सततं। ते नरकम् एव गच्छन्ति, पशुयोनिषु, तत्रापि हिंस्रपशुयोनिषु
तेषामपि जीवनं यदि वयं पश्यामः तर्हि सर्पाणां व्याघ्रसिंहानां तेषां जीवनं ते सर्वदा भीताः भययुक्ताः ते तेषां श्वासोश्वासमपि यदि वयं पश्यामः तर्हि ते सर्वदा भीताः बिलेषु विद्यमानाः तत्र श्वासोश्वासमपि कर्तुं न प्रभवन्ति तादृशी तेषाम् अवस्था भवति तर्हि एते नराधमाः आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यान्त्यधमाम् एते नराधमाः मूढाः तर्हि पशुयोनिषु अथवा वनस्पतयः वा भवन्तु तादृशीं योनिं ते प्राप्नुवन्ति तेन कारणेन एताः योनयः यः सर्वाः सन्ति एताः भोगयोनयः केवलं मनुष्यजन्म एतादृशः भवति यत्र मनुष्यः एव विवेकं कर्तुं शक्नोति सः एतत् अवगन्तुं शक्नोति तेन एव सः स्वचित्तं शुद्धं कर्तुं शक्नोति परमात्मानं प्राप्तुं शक्नोति अत्यन्तिकं सुखं प्राप्तुं शक्नोति एषः यः जन्म मरण शृङ्खला निरन्तरं प्रवर्तमाना भवति ततः मुक्तः भवेत् पुनर्जन्म तस्य न विद्यते एतादृशं स्थानं सः प्राप्तुं शक्नोति केवलं मनुष्यः दुर्लभं मानुष्ये जन्म अतीव दुर्लभ तत्रापि यदि एतादृशः विवेकः भवति आत्मानात्मविवेकः षड्विध सम्पत् यस्य भवति स ततोपि उत्तमः जनः अतः एतादृशः ये आसुर सम्पत् युतः जनः असुराः तेषां कीदृशी दुरवस्था भवति एतस्य विस्तरेण वर्णनम् अत्र दृश्यते कैः दोषैः कैः दुर्गुणैः एते जनाः युक्ताः भवन्ति तेन कारणेन तेषां पुनर्जन्म किं 84 योनिषु भवति एवं विविध योनयः याः सन्ति पशुयोनयः अथवा वनस्पति योनयः औषध योनयः एवं भिन्न भिन्न योनिषु सः परिभ्रमति कदाचित् तस्य यदि पुण्यं वर्धते तर्हि सः मनुष्यजन्म प्राप्नोति मनुष्य जन्मनि सः यदि एतादृशं सत्संगतिः तेन यदि लभ्यते तर्हि सः विवेकं करोति एवं यदि सः विवेकं यदि करोति तेन एतत् नरकमार्गं सः त्यजति नरकमार्गः कीदृशः तर्हि कामः क्रोधः तथा लोभः एतानि त्रीणि तस्य द्वाराणि सन्ति त्रिविधं नरकस्येदं द्वारम् यत्र कामः क्रोधः तथा लोभः कामैष पूर्वमपि वयं तृतीय अध्याये दृष्टवन्तः यत् कामेश क्रोधेश रजोगुणसमुद्भवा महाशना महापाप्मा विध्येनमिह वैरी एतं वैरी इति अवगच्छति तस्य दुरासदं कामं भवान् तस्य हननं करोतु इति भगवान् तत् कथयति अत्रापि तथैव यत् एषः कामः क्रोधः लोभः त्यक्तव्यः अनेन मार्गेण न गन्तव्यः यतोहि तेन मार्गेण यः गच्छति सः नरकं प्राप्नोति तस्य जीवनं
अत्यंतं दुःखकरं क्लेशकरं वा। अतः तेन मार्गेण न गन्तव्यम्। एतैर्विमुक्तः कौन्तेय तमो द्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयो ततो याति पराम्। यहाँ त्रिभिः द्वारैः विमुक्तः भवति तेन श्रेयः प्राप्तः। अर्जुनः तु पुनः पुनः श्रेयः कथं मम लभ्येत इति गीतायां पृच्छति। भगवान् कथयति यदि एतानि त्रीणि द्वाराणि भवान् त्यजति तर्हि भवान् श्रेयः प्राप्नोति। तर्हि तत् श्रेयः अस्ति सः याति परां गतिम् अत्यन्तां श्रेष्ठां गतिम् उन्नतां गतिम्। भगवत् प्राप्तिः तेन भवति। अतः यः शास्त्रविधिम् उत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न पराम्। अतः शास्त्र विधि ये ऋषिभिः यत् कथितं तेषाम् उपदेशं यः आचरति सः परां गतिं प्राप्नोति। परन्तु शास्त्र विधिं त्यक्त्वा यः कामकारतः स्वैराचारेण वैराचारं करोति यथा काम यथा कामना भवेत् तथा व्यवहरति सा सिद्धिं न प्राप्नोति न सुखं प्राप्नोति। अतः प्रमाणं शास्त्रं कार्याकार्य विवेचनं किं कार्यं किम् अकार्यं किं करणीयं किं न करणीयम् एतादृशः सन्देहः यत्र भवति तत्र शास्त्रं प्रमाणम्। ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्थ। तर्हि शास्त्रं भवान् अवगच्छति कर्म तदनुगुणं भवान् दैवी सम्पत्ति युतः तर्हि शास्त्रानुगुणं व्यवहारः। स्वस्य ज्ञानेश्वर महाराजस्य जीवनं यदि वयं पश्यामः तर्हि तस्य पिता सः सन्यासी जातः परन्तु गुरोराज्ञया सह पुनः गृहस्थधर्मं स्वीकृतवान्। शास्त्रानुसारं तत्र निषेधः आसीत्। तर्हि तदानीन्तनकालीनः शास्त्रज्ञः पितरौ देहदण्डनं दत्तवान्। तौ द्वौ माता पितरौ तद् देहदण्डनं स्वीकृतवन्तः इन्द्रायण। तेन एतेषां बालकानां कीदृशं कष्टं जातं तत् कथां वयं जानीमः जीवने। परन्तु ज्ञानेश्वर महाराजः संपूर्ण ज्ञानेश्वरी मध्ये कुत्रापि तद्विषये स्वखेदं न प्रकटयति। किं बहुना 16 अध्याये अन्तिमे सः शास्त्र विधानोक्तं कथम आचरणीयं शास्त्रानुसारम् एव व्यवहारः कथं करणीयः तदेव कल्याणकरम् इति एव कथयति। अतः एतस्य महत्त्वम् अस्माभिः अवगन्तव्यम्। अतः शास्त्र विधिमुत्सृज्य तस्मात् शास्त्रं प्रमाणं ते कार्यव्यवस्थितौ इति अत्र भगवान् कथयति। अतः अस्मिन् अध्याये यद् दैवी गुणानां तथा आसुर गुणानां यद् वर्णनम् अस्ति अस्माकम् आत्मपरीक्षणार्थम् एषः अतीव उत्तमः अध्यायः अस्ति। एतेषां गुणानां यदि वयम् अर्थं पश्यामः चिन्तनं कुर्मः स्वमनसि आत्मपरीक्षणं कुर्मः तर्हि अस्माकम् अपि व्यवहारस्य शोधनं भवितुमर्हति चेतसः शोधनं भवितुम्। यद् अस्माभिः किं करणीयं किं न करणीयं तद् अस्माभिः अवगन्तव्यम्।
आसुर संपद अस्माभिः त्यक्तव्यम्, दैवी गुणानाम् अनुसरणं करणीयम्। एतदर्थम् एषः अध्यायः अस्माकं साधनार्थम् अत्यन्तम् उपयुक्तः अध्यायः अस्ति। एतस्य इतोपि स्पष्टीकरणं, प्रत्येकं पदस्य स्पष्टीकरणम् अस्माकं गीताशिक्षणकेन्द्रेषु यदा वयं प्रत्येकं श्लोकस्य अध्ययनं कुर्मः, प्रत्येकं पदस्य अध्ययनं कुर्मः, तदा वयं ज्ञातुं शक्नुमः। अतः एषः अध्यायः तेन अर्थेन अत्यन्तं महत्त्वपूर्णः। स्वाभाविकम्, अत्रापि अर्जुनस्य प्रश्नः कदाचित् अस्माकं मनस्यापि सः प्रश्नः आगच्छेत्, तर्हि यदि यः शास्त्रं न पालयति परन्तु तस्य श्रद्धा वर्तते, तस्य किं भवति इति अर्जुनस्य अग्रे प्रश्नः अस्ति। 17 अध्याये तस्य उत्तरं वयम् अग्रिममासे प्रथमशुक्रवासरे पश्यामः। नमस्ते। महोदयस्य वाण्या वयं सर्वे धन्याः। महोदयेन दैवीं तथा आसुरी सम्पत् सरलया शैल्या निरूपिता। भवतः विस्तृतं विवेचनं श्रुत्वा अहं धन्यास्मि। अतः नमस्कारपूर्वकं धन्यवादान् समर्पयामि। शान्तिमन्त्रेण कार्यक्रम समापयामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।